तोतैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवातनूरघोरा पापकासिनी तया न सन्वासन्तमया गिरि विचाकसे हे जामि गुङ्गिरिसन्तहस्ते विभर्सस्तवे शिवाङ्गिरिधृताङ्कुरु माहि गुंसे हे पुरुषन् शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वमिजगदयक्ष्मगुंसुवना असताद्यवोचदधिवक्ता प्रथमो देव्योऽभिककाैः सर्वाञ्जं भयः सर्वास जातु धान्यो परासुवासौजस्ताम्रो अरुणौ तपबृहो सुमङ्गला जय जैन गुं रुद्राभितो दिक्षुश्रिताः सहस्रशो वैखागुं हेडैमहे असौजो वसर्पति नीलग्रीवो उतैनङ्गोपादृसन्नदृसन्नुदहार्जः सदिष्टो मृडयाति नः नमो सुनीलग्रीवाय सहस्राक्षाय मीडुखे अथौ जयस्य सत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयो जामाजासते हस्तैखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणवान् सन्न्यस्य जायिखवा पुरसनिखङ्गदेहे जाते हेतिर्मे दुष्टमहस्ते बभूवते धनो तया स्वानुस्वतस्म्यक्ष्म्या परिभुज परिते धन्वनो हेतिरस्मानुडक्तो विश्वतः अथौ जेखदिस्वारे अस्मिन्निधेहितं मा अवदत धनुष्टकुं सहस्राक्ष उदे निशीर्यशल्यानामुखा शिवो नः सुमना भव नमस्तायुधायानातताय तिष्णवे उभाभ्यामुतते नमो वाव्यान्तवत् मानो महान्तमुत मानो अर्भकं मान उक्षन्तमुत मान उक्षितं मा मानो वधे पितरं मोदमातरं मानः प्रियासन्नो रुद्ररेरे मानस्तोकेतनये मान आयुखिमानो गोखुमानो अस्वे खुरेरिखः मानो वीरानुद्रभामिनो वधीरविघ्वन्त सतमित्वा हवामहे तोतैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवातनूरघोरा पापकासिनी तया न सन्वासन्तमया गिरि विचाकसे हे जामि गुङ्गिरिसन्तहस्ते विभर्सस्तवे शिवाङ्गिरिधृताङ्कुरु माहि गुंसे हे पुरुषन् शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वमिजगदयक्ष्मगुंसुवना असताद्यवोचदधिवक्ता प्रथमो देव्योऽभिककाैः सर्वाञ्जं भयः सर्वास जातु धान्यो परासुवासौजस्ताम्रो अरुणौ तपबृहो सुमङ्गला जय जैन गुं रुद्राभितो दिक्षुश्रिताः सहस्रशो वैखागुं हेडैमहे असौजो वसर्पति नीलग्रीवो उतैनङ्गोपादृसन्नदृसन्नुदहार्जः सदिष्टो मृडयाति नः नमो सुनीलग्रीवाय सहस्राक्षाय मीडुखे अथौ जयस्य सत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयो जामाजासते हस्तैखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणवान् सन्न्यस्य जायिखवा पुरसनिखङ्गदेहे जाते हेतिर्मे दुष्टमहस्ते बभूवते धनो तया स्वानुस्वतस्म्यक्ष्म्या परिभुज परिते धन्वनो हेतिरस्मानुडक्तो विश्वतः अथौ जेखदिस्वारे अस्मिन्निधेहितं मा अवदत धनुष्टकुं सहस्राक्ष उदे निशीर्यशल्यानामुखा शिवो नः सुमना भव नमस्तायुधायानातताय तिष्णवे उभाभ्यामुतते नमो वाव्यान्तवत् मानो महान्तमुत मानो अर्भकं मान उक्षन्तमुत मान उक्षितं मा मानो वधे पितरं मोदमातरं मानः प्रियासन्नो रुद्ररेरे मानस्तोकेतनये मान आयुखिमानो गोखुमानो अस्वे खुरेरिखः मानो वीरानुद्रभामिनो वधीरविघ्वन्त सतमित्वा हवामहे।